स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्ना स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मयि अवनिर्निमग्नास्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष गतितो मनुना स्वयम्भूः अम्भोरुहक्ष तव पादयुगं व्यचिन्तीत्। हा विभो जलमहं न्यपिबं पुरस्ताद् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोत कुम्भिसदृशः समजृम्भदास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगान् सहसूनुभिस्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति दातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरं तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तस्तोत्रहर्षुलमना परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालदिर्अवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतृन्मुनीन् शिशिरयन्नवतेरि तत्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थाने आकम्पयन् वसुमतीम् अगवेषयस्त्वं दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिडिर्विभो त्वम् आपादुकानविगणय्य सुरारिकेटान् दंशाङ्कुरेण वसुधाम् अदधास्सलीलम् अभ्युद्धरन्नतधरां दशनाग्रलग्नम् उस्ताङ्गुराङ्गित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलदेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।